हरिमहताम् भगिरुचिभिः अशोभिर्वा देवीमधुरैः अनुच्छायाभिस्ते अरुणकरणिश्रीचरणिभिः इवं सर्वामुर्विमात्तां स्मरति यः सन्द्रस्यत्रस्य ध्वनहरिणशालीनयना ौर्वश्यावश्याः बाणगणिकाः मुखं बिन्दुम् कृत्वादस्तस्य ददधो जायेत्यो परम् इषे मन्मनफलाम् सज संक्षोभम् नयति वनिता इत्यति लघु त्रिलोकीमप्याशुभ्रमयति लिन्दुस्तयुगाम् किरन्ती मङ्गेभ्यः किरणनि कुरुम्बामृतरसंहित्वा माधत्ते मम करशिला मूर्तिमिवयः स सर्पाणां दर्पम् शमयति शकुन्दाधिपैवा कर पृष्टा दृष्ट्या सुखयति सुधाधारशिरया तडिल्लेखा तन्वीं कपनशशिवियुज्ज पदवीम्

ैरवति रुद्रक्षपयते तिरस्कुर्वेतात् समपि वपुरीश स्थिरयति सदा स्था पूर्वः सर्वम् अदिदमनुगृह्णाति च शिवः मालं याक्षणचरितर्भूलतिकयोः त्रयाणाम् देवानाम् त्रिगुणजनितानां तव शिवे प्राप्नोति विरतिं नाशं कीनाशो भजति धन दयाति निधनं नितन्त्री माहेन्द्री निरतिरपि सम्मिलितदृशा गृहासंहारेऽस्मिन् विहरति सति पत्पतिरसौ जपो तस्य दरदलितनीलोत्पलरुच గారు <laughs>

यमाराध्यन् भक्त्या प्रविशशिशुची नाम विषये शुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं वं ऋषिवसमानव्यवसितां ययोकान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तर्भान्ता विलस